ஐந்து மலை கதிபதி ஸ்ரீ பஞ்சகிரி வாசனே. नारायण पूजा अद्य पूर्वोक्त एवं गुण विशेषण विशिष्टायाम् अस्यां तिथौ नक्षत्रे राशौ जातस्य शर्मणः मम सकुटुम्बस्य समस्त दुरितोपशमन सर्वापत्शान्तिपूर्वक सकलमनोरथसिद्ध्यर्थम् यथाशक्ति सत्यनारायणपूजां करिष्ये। पुष्पाक्षतान् गृहीत्वा नीलवर्णं पीतवस्त्रम् ध्यायेत् श्रीवत्सभूषितम् गोविन्दं गोकुलानन्दम् ब्रह्माद्यैरपि पूजितम्। श्रीसत्यनारायणस्वामिने नमः। ध्यायामि। आवाहये गुणातीतम् सत्यनारायणं प्रभुम् लोकनाथं त्रिलोकेशं कौस्तुभाभरणं हरिम्। श्रीसत्यनारायणस्वामिने नमः। आवाहयामि। अथ प्राणप्रतिष्ठा। ॐ अस्य श्रीप्राणप्रतिष्ठा महामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः ऋग्यजुस्साम अथर्वाणि छन्दांसि सकलजगत्सृष्टिस्थितिसंहारकारिणी प्राणशक्तिः परा देवता। आं बीजम् ह्रीं शक्तिः क्रों कीलकम् प्राणप्रतिष्ठापने विनियोगः। आं अङ्गुष्ठाभ्यां नमः। ह्रीं तर्जनीभ्यां नमः। क्रों मध्यमाभ्यां नमः। आं अनामिकाभ्यां नमः। ह्रीं कनिष्ठिकाभ्यां नमः। क्रों करतलकरपृष्ठाभ्यां नमः। आं हृदयाय नमः। ह्रीं शिरसे स्वाहा। क्रों शिखायै वषट्। आं कवचाय हुं। ह्रीं नेत्रत्रयाय वौषट्। क्रों अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। रक्ताम्बोधिस्तवोल्लसदरुणसरोजादिरूढाकराब्जैः पाशं गोदण्डमीक्षूद्भवमणिगुणमभ्यङ्कुशं पञ्चबाणान् बिभ्राणाश्रुकपालं त्रिनयनलसितापीनवक्षोरुहाढ्या।